अथ श्री सत्यनारायण मंगल स्तोत्रम्। सत्यावतार रूपाय मंगलाभरणांघ्रये पंपातीरनिवासाय सत्यदेवाय मंगलम्। स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारम्। सत्यदेवाय मंगलम्। द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मंगलम्। सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मंगलम्। सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मंगलम्। अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मंगलम्। पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मंगलम्। सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मंगलम्। अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मंगलम्। श्रीकृष्णशास्त्रिणाबद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मंगलम्। सत्यावताररूपाय मंगलाभरणांघ्रये पंपातीरनिवासाय सत्यदेवाय मंगलम्। स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारम्। सत्यदेवाय मंगलम्। द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मंगलम्। सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मंगलम्। सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मंगलम्। अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मंगलम्। पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मंगलम्। सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मंगलम्। अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मंगलम्। श्रीकृष्णशास्त्रिणाबद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मंगलम्। सत्यावताररूपाय मंगलाभरणांघ्रये पंपातीरनिवासाय सत्यदेवाय मंगलम्। स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारम्। सत्यदेवाय मंगलम्। द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मंगलम्। सत्यनारायणायास्तु
सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम् सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम् अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम् पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम् सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम् अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम् श्रीकृष्णशास्त्रिणाबद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम् सत्यावताररूपाय मङ्गलाभरणाङ्घ्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम् स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम् द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम् सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम् सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम् अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम् पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम् सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम् अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम् श्रीकृष्णशास्त्रिणाबद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम् सत्यावताररूपाय मङ्गलाभरणाङ्घ्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम् स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम् द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम् सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम् सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम् अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम् पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय
सत्यरूपाय मङ्गलं सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम् अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम् श्रीकृष्णशास्त्रिणाबद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम् सत्यावताररूपाय मङ्गलाभरणाङ्घ्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम् स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम् द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम् सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम् सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम् अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम् पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम् सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम् अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम् श्रीकृष्णशास्त्रिणाबद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम् सत्यावताररूपाय मङ्गलाभरणाङ्घ्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम् स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम् द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम् सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम् सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम् अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम् पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम् सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम् अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम् श्रीकृष्णशास्त्रिणाबद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम् सत्यावताररूपाय मङ्गलाभरणाङ्घ्रये
पम्पातीरनिवासाय सत्यदेवाय मङ्गलम् स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम् द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम् सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम् सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम् अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम् पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम् सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम् अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम् श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम् सत्यावताररूपाय मङ्गलाभरणाङ्घ्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम् स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम् द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम् सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम् सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम् अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम् पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम् सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम् अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम् श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम् सत्यावताररूपाय मङ्गलाभरणाङ्घ्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम् स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम् द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम् सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम् सत्याय सत्यरूपाय
सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम् अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम् पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम् सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम् अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम् श्रीकृष्णशास्त्रिणाबद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम् सत्यावताररूपाय मङ्गलाभरणाङ्घ्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम् स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम् द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम् सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम् सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम् अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम् पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम् सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम् अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम् श्रीकृष्णशास्त्रिणाबद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम् सत्यावताररूपाय मङ्गलाभरणाङ्घ्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम् स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम् द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम् सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम् सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम् अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम् पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम् सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम्
अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम्। श्रीकृष्णशास्त्रिणाबद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम्। सत्यावताररूपाय मङ्गलाभरणाङ्घ्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम्। स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम्। द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम्। सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम्। सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम्। अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम्। पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम्। सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम्। अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम्। श्रीकृष्णशास्त्रिणाबद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम्। सत्यावताररूपाय मङ्गलाभरणाङ्घ्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम्। स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम्। द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम्। सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम्। सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम्। अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम्। पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम्। सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम्। अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम्। श्रीकृष्णशास्त्रिणाबद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम्। सत्यावताररूपाय मङ्गलाभरणाङ्घ्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम्। स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं
सत्यदेवाय मङ्गलम्। द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम्। सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम्। सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम्। अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम्। पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम्। सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम्। अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम्। श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम्। सत्यावताररूपाय मङ्गलाभरणाङ्घ्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम्। स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम्। द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम्। सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम्। सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम्। अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम्। पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम्। सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम्। अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम्। श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम्। सत्यावताररूपाय मङ्गलाभरणाङ्घ्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम्। स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम्। द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम्। सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम्। सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम्। अनन्तपद्मनाभाय
माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम् पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम् सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम् अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम् श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम् सत्यावताररूपाय मङ्गलाभरणाङ्घ्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम् स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम् द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम् सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम् सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम् अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम् पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम् सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम् अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम् श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम् सत्यावताररूपाय मङ्गलाभरणाङ्घ्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम् स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम् द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम् सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम् सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम् अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम् पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम् सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम् अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम्
श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम् सत्यावताररूपाय मङ्गलाभरणाङ्घ्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम् स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम् द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम् सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम् सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम् अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम् पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम् सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम् अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम् श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम् सत्यावताररूपाय मङ्गलाभरणाङ्घ्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलम् स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलम् द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम् सत्यनारायणायास्तु सेव्यमानाय निर्जरः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम् सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम् अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम् पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम् सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम् अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम् श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम्